नमो नमः। मम नाम लुसी साहू। अहं केन्द्रीयसंस्कृतविश्वविद्यालय श्री सदाशिव परिसरस्य द्वितीयवर्षस्य छात्रा अस्मि। अद्य अहं पाठ्यचर्चाविषये किञ्चित् वक्तुम् इच्छामि। पाठ्यचर्चा इति शब्दस्य आङ्ग्लभाषायां नाम अस्ति करिकुलम्। करिकुलम् इति शब्दः लाटिन् भाषायाः क्यूरे इति शब्दः आनीतः, यस्यार्थः भवति धावनक्षेत्रम्। पाठ्यचर्यायां समस्तानुभवाः सम्मिलिताः सन्ति, यान् बालकः स्वविद्यालये प्राप्नोति। विशेषतः विद्यालये जायमानानां सम्पूर्णक्रियाकलापानां समूहः एव पाठ्यचर्या। अस्याः पाठ्यचर्यायाः अर्थः त्रिधा विभज्यते: शाब्दिकार्थः, सङ्कुचितार्थः, व्यापकार्थः चेति। शाब्दिकार्थः: पाठ्ययुक्तचर्या, पाठ्यचर्या। अत्र स्थितपाठ्य इति शब्दस्य अर्थः भवति पठितुं योग्यः, पाठयितुं योग्यः विषयवस्तुः, सामग्री च। एवं चर्या इति शब्दस्य अर्थः भवति नियमपूर्वकम् अनुसरणम्, अनुकरणं वा। अतः पाठ्यचर्यायाः सम्पूर्णम् अर्थः भवति पठितुं योग्यः, पाठयितुं योग्यः विषयवस्तुनः नियमपूर्वकम् अनुसरणम्, अनुकरणं वा। सङ्कुचितार्थः: पुस्तकीय ज्ञानप्रदानस्य व्याख्या एव पाठ्यचर्यायाः सङ्कुचितार्थः भवति। व्यापकार्थः: पाठ्यचर्या नाम ताभिः क्रियाभिः, कलाभिः च ये कक्षायाः अन्तः, कक्षायाः बहिः समायोजयन्ति। पाठ्यचर्यायां ते समस्तानुभवाः सम्मिलिताः सन्ति, यान् बालकः स्वविद्यालयनिर्देशने प्राप्नोति। पाठ्यचर्या चतुर्धा विभज्यते, यथा अन्तःपाठ्यचर्या, बाह्यपाठ्यचर्या, शून्यपाठ्यचर्या, सामाजिकपाठ्यचर्या चेति। पाठ्यचर्यायाः महत्त्वं: पाठ्यचर्या बालकान् सर्वाङ्गीणविकासस्य आधारः वर्तते। पाठ्यचर्या शैक्षिकव्यवस्थानां निर्धारणे समायोजकः भवति। पाठ्यचर्या औपचारिक अनौपचारिक अनुभवानां सन्तुलनं पाठ्यचर्यामाध्यमेन भवति। पाठ्यचर्या छात्रेषु स्वतन्त्रता, मौलिकता, सृजनशीलतादि वैयक्तिकगुणानां विकासार्थः आधारः भवति। पाठ्यचर्यायाः सिद्धान्तानि: पाठ्यचर्यायाः सिद्धान्तानि प्रथमतः जीवनसम्बन्धसिद्धान्तानि, शैक्षिक उद्देश्य अनुरूपितसिद्धान्तः, आदर्शव्यवहार अनुरूपितसिद्धान्तः, उपयोगितायाः सिद्धान्तः, बालकेन्द्रितायाः सिद्धान्तः, सृजनात्मकतायाः सिद्धान्तः, कार्यक्रीडासिद्धान्तः, संस्कृतिसभ्यताश्च ज्ञानसिद्धान्तः, विविधतायाः नम्रतायाश्च सिद्धान्तः, अग्रदर्शितायाः सिद्धान्तः। नमो नमः।